नमस्कारः। अत्र भवतां समेषाम् अस्याम् एपीजी पाठशालायां सुस्वागतम्। अहं डॉक्टर रामचंद्र शर्मा, सहायकाचार्यः, न्यायवैशेषिक विभागे श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालय। अहं तावत् न्यायसिद्धान्तमुक्तावल्याः शब्दखण्डमाश्रित्य अत्र कक्षाः प्रचालयन्नस्मि। एषा अष्टमी कक्षा। पूर्वकक्षासु मया शब्दप्रमाणमधिकृत्य विविधाः विषयाः निरूपिताः। तेषु शाब्दबोधप्रक्रिया, शक्तेः स्वरूपं, शक्तिग्राहकतत्त्वानि, विशिष्टे शक्तिः, लक्षणायाः स्वरूपं, पदविभागः, समासशक्तिविचारः इत्येतेषां विषयाणां निरूपणं सञ्जातम्। अथेदानीं शाब्दबोधस्य यानि सहकारिकारणानि अतिरिक्तानि संगृह्यन्ते तेषां निरूपणम् अवशिष्यते। अतः अस्यां कक्षायां मया तेषामेव निरूपणं क्रियते। आसक्तिः, योग्यता, आकांक्षा, तात्पर्यं च गृह्यते। एतेषां ज्ञानं सहकारिकारणं भवति। यथोक्तं ग्रंथकारेण आसक्तिर्योग्यता आकांक्षा तात्पर्यज्ञानमिष्यते कारणम् इति। अत्रेदं बोध्यं शाब्दबोधं प्रति वृत्तिज्ञानसहकृत पदज्ञानजन्य पदार्थोपस्थिति माध्यमेन पदज्ञानस्य कारणता भवति। इत्येवं कार्यकारणभावे स्वीकृतेपि गिरिर्भुक्तम् अग्निमान् देवदत्तेन बह्निना सिञ्चति घटः कर्मत्वम् आनयनं कृतिः इत्येवं रूपेण पदसमूहे समुपस्थिते वृत्तिज्ञानसहकृत पदज्ञानजन्य पदार्थस्मरणमाध्यमेन पदज्ञानरूपस्य कारणस्य सत्त्वेपि शाब्दबोधो न भवति। तत्र देवदत्तेन भुक्तं गिरिरग्निमान् इत्येवं शाब्दबोधो अभिप्रेतः, किन्तु पदानां सम्यक् सन्निधानाभावात् न भवति शाब्दबोधः। एवमेव बह्निना सिञ्चति इत्यत्र बह्नौ सेककरणत्वाभावेन योग्यताभावात् न शाब्दबोधः। घटः कर्मत्वम् आनयनं कृतिः इत्यत्रापि प्रकृतिप्रत्ययपदार्थयोः उपस्थितौ अपि परस्पराकाङ्क्षाभावात् न घटकर्मकम् आनयनं कार्यम् इत्येवं शाब्दबोधः। अतः आसक्तिज्ञानं, योग्यताज्ञानं, आकाङ्क्षाज्ञानं, तात्पर्यज्ञानं च शाब्दबोधे सहकारिकारणं भवति। तत्र आसक्तिः पदसमूहनिष्ठा अव्यवधानेन पदोच्चारणप्रयुक्त सन्निधिरूपा। सा यदि स्वरूपसती कारणं स्वीक्रियते तदा गिरिर्भुक्तमग्निमान् देवदत्तेन इत्यादौ गिरिरग्निमान् इति उभयोः पदयोः अव्यवधानभ्रमात् अग्निविशिष्ट गिरेर्बोधो अनुभवसिद्धो न जायेत। स्वरूपसत्तया तत्र आसक्तेरभावात्। अतः स्वरूपसती आसक्तिर्न कारणम् अपितु भ्रमप्रमा साधारणम् आसक्तिज्ञानमेव कारणम् इति बोध्यम्। तत्र आसक्तेः स्वरूपं किम् इति संग्राह्यम्। आसक्तेः स्वरूपं प्रकाशेन ग्रंथकारो निगदति। सन्निधानं तु पदस्यासक्तिरुच्यते इति। अर्थात् पदानां परस्परं शाब्दबोधानुकूलं यत् सन्निधानं तदेव आसक्ति पदार्थः। तस्य लक्षणं
समुपस्थापयन्नाह अन्वय प्रतियोग्यनियोगी पदयो रव्यवधानमासक्ति इति। अयं भावः अन्वयस्तावत् शाब्दबोध विषयीभूतः संसर्गः। यथा गामानय इत्यत्र द्वितीयान्तगोपदार्थस्य आनयन पदार्थेन निरूपकत्व संसर्गः तत्प्रतियोगी गोकर्मत्वम् अनुयोगी आनयनम् तादृशार्थबोधकयोः द्वितीयान्त गोपद आनयन पदयोः अव्यवधानम् अविलम्बः आसक्ति पदार्थः। तथा च पदानाम् अविलम्बेनोच्चारणं सन्निधिः इति बोध्यम्। भ्रमप्रमासाधारणं तज्ज्ञानं शाब्दबोधे कारणम्। अत एवोक्तं क्वचिद् व्यवहितेऽपि अव्यवधानभ्रमात् शाब्दबोधात् इति। इत्थं च यत्पदार्थेन सह यत्पदार्थस्य अन्वयोपेक्षितः तयोः अव्यवधानेन उपस्थितिः शाब्दबोधे कारणम् इति। तेन गिरिर्भुक्तमग्निमान् देवदत्तेन इत्यादौ न शाब्दबोधः। नीलो घटो द्रव्यं पटः इत्यत्र घटो द्रव्यं नीलः पटः इत्याकारक शाब्दबोधेच्छया समुच्चारिते वाक्ये यद्यपि तादृशबोधानुकूला आसक्तिर्नास्ति तथापि समानविभक्तिकत्वेन आसक्तिभ्रमात् नीलाभिन्नो घटः द्रव्याभिन्नो पटः इति शाब्दबोधः संपद्यते। तत्र योग्यता सत्वात् शाब्दबोधः प्रमात्मक एव भवति। आसक्तिभ्रमः शाब्दभ्रमे प्रयोजको नास्ति अपितु योग्यता भ्रम एव। तद्यथोक्तं ग्रन्थकारेण। नीलो घटो द्रव्यं पट इत्यादौ आसक्तिभ्रमात् शाब्दबोधः आसक्तिभ्रमात् शाब्दभ्रमाभावेऽपि न क्षतिः इति। इदानीं पदपदार्थस्मरण प्रक्रिया बोध्या। पदानाम् अव्यवधानेन उपस्थितिः शाब्दबोधे कारणं भवतीति समुपस्थापितम्। बहुविशेषण विशिष्टे वाक्ये सर्वेषां पदानाम् अव्यवधानेन उपस्थितिः कथं जायते इति शङ्कोत्थापनपूर्वकं ग्रन्थकारेण उक्तं। ननु यत्र छत्री कुण्डली वासस्वी देवदत्त इत्याद्युक्तं तत्रोत्तरपदस्मरणेन पूर्वपदस्मरणस्य नाशात् अव्यवधानेन तदुत्तरपदस्मरणा संभव इति। तात्पर्यमिदं यत् पूर्वपदेन सह उत्तरपदस्य व्यवधानरहिता समुपस्थितिः आसक्तिः सा शाब्दबोधे कारणम् इति नियमस्तावत् सुव्यवस्थापितः। किन्तु यत्र वाक्यविशेषे बहूनां विशेषणानां सहैव प्रयोगः क्रियते तत्र विशेष्यवाचकपदश्रवणकाले पूर्वपदानां नष्टत्वात् तद्विषयकस्मरणम् अपि नष्टं संजायते। योग्यविभुविशेषगुणानां सोत्तरवर्ती गुणनाश्यत्वनियमात्। अर्थात् विभूनाम् आकाशात्मनां ये प्रत्यक्षयोग्या विशेषगुणा भवन्ति ते सोत्तरवर्ती गुणेन विनाश्यन्ते इति नियमो विद्यते। तथा हि आकाशस्य विशेषगुणो यः शब्दः स सोत्तरवर्ती शब्देन विनाश्यते। एवमेव आत्मनो ये विशेषगुणा ज्ञानेच्छादयो तेऽपि सोत्तरवर्ती गुणेन विनाश्यन्ते। तथा च प्रकृते कुण्डली इति पदस्मरणेन छत्री इति पदस्य स्मरणं नष्टं भवति। एवं सति सर्वत्र वाक्यश्रवणकाले पूर्वपदस्य तत्स्मरणस्य च नष्टत्वेन तत्र सर्वेषां पदार्थानाम् अव्यवधानेन समुपस्थितिर्नैव भवितुम् अर्हति। इत्थं पदानाम् अव्यवधानेन उपस्थितिरूपा आसक्तिः शाब्दबोधे कथं
कारणं भवितुम् अर्हति। अत्र विषये ग्रन्थकारेण समाधानं प्रदत्तम्। प्रत्येकपदानुभवजन्यसंस्कारैः चरं तावत् पदविषयकस्मरणस्य अव्यवधानेनोत्पत्तेः नानासन्निकर्षैः एकप्रत्यक्षस्येव नानासंस्कारैः एकस्मरणोत्पत्तेरपि सम्भवात्। तावत् पदसंस्कारसहित चरमवर्णज्ञानस्य उद्बोधकत्वात्। कथमन्यथा नानावर्णैः एकपदस्मरणम् इति। अयं भावो यत् एतादृशस्थले यद्यपि तत्तत्पदविषयकस्मरणव्यक्तीनां भेदो भवति, उत्तरपदविषयकस्मरणेन च पूर्वपदविषयकस्मरणस्य नाशोऽपि भवति, तथापि तत्र तत्तत्पदविषयकसमूहालम्बनात्मकम् एकमेव स्मरणं संभवति। तथा हि तत्र तत्तत्पदविषयक प्रत्येक पदानुभवजन्य तत्तत्पदविषयक प्रत्येक संस्कारैः चरमपदश्रवणकाले तस्यैव चरमपदस्य उद्बोधकत्वात् सर्वेषां पदानाम् एकं समूहालम्बनात्मकं स्मरणं संभवति। तेन च शाब्दबोधो जायते। अतः आसक्तिशाब्दबोधयोः कार्यकारणभावे न काचिदपि अनुपपत्तिः। अत्र विषये दृष्टान्तरूपेण युक्तिं प्रदर्शितवान् ग्रन्थकारः। तथा हि यथा यत्र एकस्मिन् काले घटेन सह चक्षुसंयोगः पटेन च सह चक्षुसंयोगो जायते, तत्र नानासन्निकर्षेण इमौ घटपटौ स्तः इत्याकारकम् एकमेव समूहालम्बनात्मकं प्रत्यक्षम् अनुभवसिद्धं भवति। तथैव नानासंस्कारैः एकं समूहालम्बनात्मकं स्मरणमपि संभवति इति समवधारणीयम्। यद्येवं न स्वीक्रियते तदा नानावर्णैः एकपदस्यापि स्मरणं न संभवति। अतः पूर्वपूर्वपदानुभवजन्य संस्कार सहकृतेन चरमपदश्रवणेन तावत्पदविषयकः समूहालम्बन रूपः एकः स्मरणात्मकः बोधः जायते। तथा च विशेष्ये विशेषणं तत्रापि विशेषणान्तरम् इति न्यायेन तत्र शाब्दबोधो निष्पद्यते। खले कपोतन्यायेन अन्वय बोध प्रक्रिया। पूर्वोक्त प्रकारेण युगपत् सर्वेषां पदानां पदार्थानां च स्मरणे सति विशेष्ये विशेषणम् इति रीत्यैव विशिष्टबोधः संभवति, न तु विशिष्टस्य वैशिष्ट्यम् इति रीत्या विशिष्टवैशिष्ट्यावगाहि बोधः। यतो हि विशिष्टवैशिष्ट्यावगाहि बोधं प्रति विशेषणतावच्छेदकप्रकारकज्ञानं कारणं भवति। प्रकृते च तादृशं ज्ञानं पूर्वं नास्ति। अतः तादृशबोधोपपत्तये प्राचीनमतेन पदार्थस्मरणपूर्वकम् अन्वयबोधप्रक्रियां प्रदर्शयन् ग्रन्थकारो निगदति। परन्तु तावत्पदार्थानां स्मरणात् एकदैव खले कपोतन्यायेन तावत्पदार्थानां क्रियाकारकभावेन अन्वयरूपः शाब्दबोधो भवतीति केचित्। वृद्धा युवानः शिशवः कपोताः खले यथामी युगपत् पतन्ति तथैव सर्वे युगपत्पदार्थाः परस्परेणान्वयिनो भवन्ति। अयं भावः। एकस्मिन् खले वृद्धाः युवानः शिशवः भिन्नाः भिन्नाः कपोताः युगपदेव यथा पतन्ति तथैव तावत्पदैः समुपस्थापितानां पदार्थानां परस्परं क्रियाकारकभावेन यथायोग्यम् अन्वयबोधः संजायते। तथा च विशिष्टवैशिष्ट्यावगाहिरीत्यापि पदार्थानां शाब्दबोधोऽपि संभवत्येव। अत्रैव
मतांतरम ग्रंथकारेण समुपस्थापितम वैशेषिक दर्शन भाष्यकाराणां प्रशस्त पादाचार्याणां मतम उपस्थापयन् ग्रंथकारो निगदति। अपरेतु यद्यदाकांक्षितं योग्यं सन्निधानं प्रपद्यते तेन तेनान्वितः स्वार्थः पदैरेवावगम्यते। तथा च खंडवाक्यबोधानन्तरं तथैव पदार्थस्मृत्या महावाक्यार्थबोधः इत्याहुः। तात्पर्यमिदं यत् प्रकृतिप्रत्ययपदार्थानां क्रियाकारक पदार्थानां च परस्परम् आकांक्षा भवति। तथा च यस्य येन आकांक्षा तस्य तेन सह अन्वयः परिगृह्यते। यथा घटमानय इत्यत्र घटम आनय इति पदद्वयम्, तत्रापि घट इति प्रकृतिपदम्, अम इति प्रत्ययपदम्। आनय इत्यत्र आंग पूर्वक नि प्रकृतिः लोट्लकार स्थानीयः सिप् इति प्रत्ययः। तथा च घट अम इति परस्पर साकांक्षयोः पदार्थयोः घटीयत्वं कर्मत्वम् इत्याकारक खंडवाक्यान्वयो जायते। एवं आनय इत्यनेन आनयनं कार्यम् इत्याकारकान्वयबोधः इत्येवं क्रियाकारक पदार्थोपस्थितौ तेषाम् आकांक्षावशात् परस्परं घटकर्मकम् आनयनं कार्यम् इत्याकारको महावाक्यार्थबोधो जायते। अत्र च विशेषणज्ञानस्य पूर्वं सत्त्वेन विशिष्टवैशिष्ट्यावगायिबोधः संभवति। एवं छत्री कुंडली वासस्वी देवदत्त इत्यादावपि परस्पराकांक्षावशात् शाब्दबोधो जायते। इदानीं स्फोटवादनिरासः यथा ग्रंथकारेण समुपस्थापितः वैयाकरणैः स्फोटात्मकः ध्वनिभिन्नः कश्चिन् नित्यः शब्दः वाचकत्वेन अंगीक्रियते। तत्र वर्णानाम् उच्चरित प्रध्वंसी रूपत्वात् न सर्वेषाम् एकदा समुपस्थितिः संभवति। अतस्तावद्वर्णाभिव्यङ्ग्यः पदस्फोटः तत्र वाचकत्वेन ग्राह्यः इति हि तेषां मतं। तन्मतं निरसितुं ग्रंथकारेणोक्तम् एतेन तावद्वर्णाभिव्यङ्ग्यः पदस्फोटोऽपि निरस्तः तत्तद्वर्ण संस्कार सहित चरम वर्णोपलम्भेन तद्व्यञ्जकेनैवोपपत्तेः इति। अत्रेदं बोध्यं स्फुटति अभिव्यक्ति भवति अर्थो यस्मात् इति स्फोटः अर्थ प्रकाशकः शब्दः। स च वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः, वर्णजातिस्फोटः, पदजातिस्फोटः, वाक्यजातिस्फोटः, अखंडपदस्फोटः, अखंडवाक्यस्फोटश्च इत्येवं रूपेण अष्टधा विभज्यते। अत्र विषये वैयाकरणानाम् इयं युक्तिः यत् वर्णास्तावद् वाचकाः न भवितुमर्हन्ति। यदि तेषां वाचकत्वम् अंगीक्रियते तदा विकल्पो भवति यत् ते प्रत्येकं वाचकाः सम्भूय वा आद्ये प्रत्येकं वर्णस्य वाचकत्वे एकस्मिन् वर्णे समुच्चारिते द्वितीयादिवर्णोच्चारणं निरर्थकं स्यात्। यदि सम्भूय वाचकत्वम् उच्यते तदा युगपत् वर्णानाम् उत्पत्तेः अभिव्यक्तेर्वा असंभवात् समुदायाभावे न तेषां वाचकत्वं सिद्ध्यति। अतः अगत्या तावद्वर्णाभिव्यङ्ग्यः स्फोटः जात्याद्यर्थवाचकः स्वीकरणीय एव इति मतमिदं नैयायिकैः निरस्यते। तेषामयमाशयः यत् पदश्रवणकाले तत्तत् पदश्रवणजन्य संस्कार सहकृतेन चरमवर्णानुभवेन स्मृत्या वा तावद्वर्णानां पदभावे जाते तेनैव तत्तदर्थानां समुपस्थितिः संभवति। अतः तदर्थं
पृथक् स्फोटकल्पनं न युक्तिसङ्गतम्। इदानीम् अर्थाध्याहारवादिनां मतं यथा ग्रन्थकारेण खण्डितम्। अत्र विषये अर्थाध्याहारवादिना वदन्ति यत् यत्किञ्चित् पदजन्यपदार्थोपस्थितिसत्त्वे अर्थस्मरणसमूहादेव शाब्दबोधो जायते। तथा च अवान्तरवाक्यार्थबोधपूर्वक महावाक्यार्थबोधे अवान्तरवाक्यार्थस्मरणं कारणं न तु समूहालम्बनस्मरणं न वा पदजन्यपदार्थस्मरणं वा। लाघवेन पदार्थस्मरणस्यैव कारणत्वम् अंगीकार्यम्। अतः द्वारम् इति पदप्रयोगे न पिधेहि इति पदाध्याहारः किन्तु अर्थाध्याहार एवेति। तन्मतं खण्डयितुं ग्रन्थकारः वदति इदं तु बोध्यं यत्र द्वारम् इत्युक्तं तत्र पिधेहि इत्यादि पदस्य ज्ञानादेव बोधो न तु पिधानादिरूपार्थ ज्ञानात् पदजन्य पदार्थोपस्थितेः तत्तच्छाब्दबोध हेतुत्वात् इति। तथा च यदि अर्थज्ञानमात्रमेव शाब्दबोधोपयोगी न तु तादृशानुपूर्वी विशिष्टा पदजन्यपदार्थोपस्थितिरिति स्वीक्रियते तदा द्वारं कर्मत्वं पिधानं कृतिः इति वाक्यादपि द्वारकर्मक पिधानानुकूलान्वयबोधः स्यात् न च आनुभविकः। तस्मात् द्वारं पिधेहि इत्याकारकानुपूर्वी रूप आकांक्षा ज्ञानस्य हेतुत्वम् अवश्यं वाच्यम्। तथा सति तादृशाकांक्षा ज्ञानार्थं पिधेहि इति पदाध्याहार आवश्यक एवेति नैयायिकानाम् आशयः। अत्र विषये उपपत्त्यन्तरमपि समुपस्थापयति ग्रन्थकारः। किंच क्रियाकर्मपदानां तेनैव रूपेण सहसाकांक्षत्वात् तेन क्रियापदं विना कथं शाब्दबोधः। तथा पुष्पेभ्यः इत्यादौ स्पृहयति इत्यादि पदाध्याहारं विना चतुर्थ्यनुपपत्तेः पदाध्याहार आवश्यकः। तात्पर्यमिदं यत् स्पृहेरीप्सितः इति पाणिनिसूत्रानुसारं स्पृहार्थक धातुयोगे ईप्सितः संप्रदानसंज्ञो भवति। तथा च पुष्पेभ्यः इति पदप्रयोगानन्तरं स्पृहयति इति पदप्रयोगे सत्येव तादृश चतुर्थ्युपपत्तिः नान्यथा। अतः पदाध्याहार एव तत्र आवश्यकः। तथा च सर्वत्र पदाध्याहार एव आचार्याणां सहमतिम् अवधार्य साकांक्ष पदाध्याहार एव शाब्दबोध हेतुः न तु अर्थाध्याहार इति नैयायिकानाम् अभिमतम्। इदानीं योग्यतायाः स्वरूपं समवधारणीयं। योग्यतास्वरूपं प्रतिपादयन्नाह ग्रन्थकारः पदार्थे तत्र तद्वत्ता योग्यता परिकीर्तिता। एक पदार्थे अपर पदार्थ संबंधो योग्यता तज्ज्ञानाभावाच्च बन्हिना सिंचति इत्यादौ न शाब्दबोधः इति। तात्पर्यमिदं यत् ययोः पदार्थयोः परस्पर संसर्गबोधो वाक्येन इष्टः तौ यदि परस्पर संबद्धौ भवितुम् अर्हतः तदैव तयोः परस्परमन्वयबोधः नान्यथा। यथा बन्हिना सिंचति इति वाक्यप्रयोगे कृते सति बन्हौ सेककरणत्वाभावेन परस्परान्वययोग्यता नास्ति, अतो न शाब्दबोधः। अतः अर्थाबाधरूपा योग्यता शाब्दबोधे आवश्यक कारणरूपा इति बोद्धव्यम्। यथा पयसा सिंचति इत्यत्र तादृशयोग्यता सत्त्वेन पयः करणक सेचनानुकूल कृतिमान् इत्याकारक शाब्दबोधो जायते। अत्र विषये मीमांसकाः वदन्ति यत् योग्यता ज्ञानं सर्वत्र न संभवति तस्य वाक्यार्थबोधरूपत्वात्।
वाक्यार्थस्य च वाक्यबोधानन्तरमेव जायमानत्वात् इति। तत्र ग्रन्थकारः एतेषां मतं समुपस्थाप्य खण्डयति। ननु एतस्याः योग्यतायाः ज्ञानं शाब्दबोधात् प्राक् सर्वत्र न सम्भवति वाक्यार्थस्य अपूर्वत्वात् इति चेन्न। तत्तत्पदार्थस्मरणे सति क्वचित् संशयरूपस्य क्वचित् निश्चयरूपस्य योग्यता ज्ञानस्य सम्भवात् इति। तात्पर्यमिदं यत् पदश्रवणानन्तरं वृत्त्या पदार्थोपस्थितौ सत्यां क्वचित् संशयरूपं क्वचित् निश्चयरूपं योग्यता ज्ञानं सम्भवति। तद्यथा नीलो घटो द्रव्यं पटः इति वाक्ये नीलपदार्थस्य घटपदार्थेन सह अन्वयबोधे प्रथमान्त घटपदार्थे प्रथमान्त नीलपदार्थान्वयो न वा इति संशयात्मकं योग्यता ज्ञानं सम्भवति। घटमानय इत्यादौ तु आनयन पदार्थे घटपदार्थान्वयस्य निश्चयात्मकं योग्यता ज्ञानं जायते। अतः योग्यता ज्ञानं संशय निश्चय साधारणं शाब्दबोधे कारणम् इति अवश्यम् अभ्युपेयम्। अत्र विषये नवीनमतं समुपस्थापयन् ग्रन्थकारो निगदति। नव्यास्तु योग्यता ज्ञानं न शाब्दबोधे कारणम् बन्धिना सिंचति इत्यादौ बन्धीकरणकत्वाभावरूप अयोग्यता निश्चयेन प्रतिबन्धान् न शाब्दबोधः। तद्भाव निश्चयस्य लौकिक सन्निकर्षाजन्य दोष विशेषाजन्य तज्ज्ञान मात्रे प्रतिबंधकत्वात् शाब्दबोधं प्रत्यपि प्रतिबंधकत्वं सिद्धम्। योग्यता ज्ञान विलंबाच्च शाब्दबोध विलंबः असिद्धः इत्याहुः। अयं भावः यद् एक पदार्थे अपर पदार्थ वत्व रूप योग्यतायाः कारणत्वं नावश्यकम्। अयोग्यता निश्चया भावस्यैव प्रतिबंधका भाव विधया शाब्दबोधे कारणत्वं स्वीकार्यम्। तेनैव सर्वत्र शाब्दबोध निर्वाहः। तथा च बन्धिना सिंचति इत्यत्र सेके बन्धीकरणत्वाभाव निश्चय रूपो अयोग्यता निश्चयः प्रतिबंधकः विद्यते। अतो न शाब्दबोध सिद्धि। इदानीम् आकांक्षायाः स्वरूपं संग्राह्यम् आकांक्षा स्वरूपं व्याकुर्वन् आह ग्रन्थकारः। यत्पदेन विना यस्या ननुभावकता भवेत् आकांक्षा इति। येन पदेन विना यत्पदस्य अन्वयाननुभावकत्वं तेन पदेन सह तस्य आकांक्षा इत्यर्थः। क्रियापदं विना कारकपदं नान्वयबोधं जनयति तेन तस्य आकांक्षा। वस्तुतस्तु क्रियाकारकपदानां सन्निधानम् आसत्या चरितार्थम् इति अयम् अभिप्रायः। येन पदेन विना यस्य पदस्य अननुभावकता अन्वयाननुभावकता अर्थात् पदार्थस्मारकता न भवेत् तेन तस्य आकांक्षा भवति। यथा घटमानय इति वाक्ये घटम् इति कारकपदम् आनय इति क्रियापदम् उभयमपि परस्परा भावे नान्वयबोध जनकम् अतः परस्पर साकांक्षम्। अतएव घटकर्मकमानयनं कार्यम् इत्याकारक शाब्दबोधो जायते। गौ व अश्वः पुरुषो हस्ति इत्यत्र आकांक्षा नास्ति अतः अत्र शाब्दबोधो न भवति। अत्र विषये वस्तुतत्त्वं समुपस्थापयन् निगदति ग्रन्थकारः। वस्तुतस्तु क्रियाकारकपदानां सन्निधानम् आसत्या चरितार्थम् परन्तु घटकर्मताबोधं प्रति घटपदोत्तर द्वितीयारूपाकांक्षा ज्ञानं कारणम्। तेन घटः कर्मत्वम् आनयनं कृतिः इत्यादौ न शाब्दबोधः। अयमेति पुत्रो राज्ञः पुरुषोपसार्यताम् इत्यादौ तु पुत्रेण सह राजपदस्य तात्पर्यग्रहसत्वात् तेनैव सह अन्वयबोधः। पुरुषेण सह तात्पर्यग्रहे तु तेनैव सह अन्वयबोधः स्यादेव इति।
तात्पर्यमिदं यत् यद्यपि शाब्दबोधे आकाङ्क्षाज्ञानं कारणं तथापि क्रियाकारकवाचकपदानां सन्निधानं तावत् आसत्यैव संजायते। किन्तु प्रकृतिप्रत्ययवाचकपदयोः तादृशाव्यवहित पूर्वत्वाव्यवहितोत्तरत्वरूप आकाङ्क्षाज्ञानम् अवश्यं कारणं वाच्यं। यथा घटनिष्ठकर्मताबोधं प्रति घटपदाव्यवहितोत्तर द्वितीया विभक्तिरूप आकाङ्क्षाज्ञानं कारणम्। अतः घटः कर्मत्वम् आनयनं कृतिः इत्यत्र न घटमानय इति वाक्यवत् शाब्दबोधनिष्पत्तिः इति बोध्यम्। एवमेव अयमेति पुत्रो राज्ञः पुरुषोपसार्यताम् इत्यत्र वाक्ये यदि पुत्रेण सह तात्पर्यग्रहो भवति तदा तेनैव सह अन्वयबोधो जायते। यदि तु पुरुषेण सह तात्पर्यग्रहः तदा तेनैव सह अन्वयबोधः समुत्पद्यते। इत्थम् आकाङ्क्षावशात् अन्वयबोधोपपत्तिः भवति इति बोध्यम्। तात्पर्यग्रहस्तत्र आकाङ्क्षाग्राहको भवति इति विभावनीयम्। इदानीं तात्पर्यस्वरूपं संग्राह्यं। तात्पर्यस्य स्वरूपं निरूपयन् ग्रन्थकारः निगदति वक्तुरिच्छा तु तात्पर्यं परिकीर्तितम् इति। एतत्पदात् अयमर्थः प्रतीतिविषयो भवतु इत्याकारिका वक्तुरिच्छैव तात्पर्यपदवाच्या। तथा च तत्तदर्थप्रतीतिच्छयोच्चरितत्वमेव पदनिष्ठं तात्पर्यमिति बोध्यम्। तस्य ज्ञानं शाब्दबोधे कारणं भवति। अस्य कारणतां प्रतिपादयति। यदि तात्पर्यज्ञानं कारणं न स्यात् तदा सैन्धवमानय इत्यादौ क्वचिद् अश्वस्य क्वचिल्लवणस्य बोध इति न स्यात्। न च तात्पर्यग्राहकप्रकरणादीनां शाब्दबोधे कारणत्वम् अस्तु इति वाच्यं तेषाम् अननुगमात्। तात्पर्यज्ञानजनकत्वेन तेषाम् अनुगमे तु तात्पर्यज्ञानमेव लाघवात् कारणमस्तु इति। वेदे ईश्वरीय तात्पर्यज्ञानस्य कारणत्वम् अस्ति। लौकिकवाक्ये लौकिकपुरुषस्य तात्पर्यं गृह्यते। वेदे तु ईश्वरीय तात्पर्यज्ञानमेव कारणं भवति इति बोध्यम्। यथोक्तं ग्रन्थकारेण इत्थञ्च वेदस्थलेऽपि तात्पर्यज्ञानार्थम् ईश्वरः कल्प्यते इति। तथा चानुमितिः वेदवाक्याधीनशाब्दबोधः तदर्थ तात्पर्यज्ञानजन्यः शाब्दत्वात् सैन्धवमानय इति वाक्यजन्य शाब्दवत् इति। अत्र तावत् समग्रस्यापि क्रमिकव्याख्यानस्य निष्कर्षरूपेण इदं समवधारणीयं यत् प्रमाणैः अर्थपरीक्षणं न्यायः। प्रमाणानि तावत् प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि इति महर्षि गौतम सूत्रोक्तानि चत्वारि। तत्र प्रत्यक्षादीनां सामान्यस्वरूपं मया प्रथमकक्षायां सम्यक् समुपस्थापितम्। शब्दप्रमाणमधिकृत्य अवशिष्टासु कक्षासु विविधाः विचाराः सम्प्रवर्तिताः। शब्दप्रमाणस्य लक्षणं यथा पूर्वम् अभिहितम्। आप्तवाक्यं शब्दः। आप्तस्तु यथार्थवक्ता यः पदार्थस्वरूपं यथारूपेण विज्ञापयितुं सक्षमः पुनश्च तेनैव रूपेण विज्ञापयति स एव आप्तः। तस्य वाक्यं शब्दप्रमाणम् इति विज्ञापितम्। तच्च शब्दप्रमाणं द्विविधं लौकिकं वैदिकं च। तत्र लौकिकम् आप्तोक्तत्वादेव प्रमाणम् अन्यत् अप्रमाणम्। वैदिकं तु सर्वमेव प्रमाणम्। सर्वज्ञ जगत्कर्त्री परमेश्वर प्रोक्तत्वात् वेदस्य सर्वांशेन प्रामाण्यं संग्राह्यम्।
अतः वेदाः समग्र सृष्टिविज्ञानस्य मूल आधारभूताः सन्ति। ते शब्दप्रमाणत्वेन आधारतया सङ्गृहीताः भवन्ति। एतेषां प्रमाणानां सम्यक् ज्ञानं तत्त्वविज्ञानार्थं परमावश्यकं। यावत् तत्त्वविज्ञानं न जायते तावत् लौकिकी प्रवृत्तिरपि सफला न भवति। पुनश्च पारलौकिकी प्रवृत्तिः परं विज्ञानं निःश्रेयससिद्धिश्च नैव सम्भवति। अतः प्रमाणाधीना प्रमेयसिद्धिः इत्युक्तमस्ति। प्रमाणानां ज्ञानं परमावश्यकं। न्यायशास्त्रं प्रमाणशास्त्रमेवोच्यते। अत्र विशेषेण प्रमाण पदार्थविवेचनपूर्वकमेव प्रमेयपदार्थानां स्वरूपं निर्धार्यते। पदार्थतत्त्वज्ञानाच्च निःश्रेयसाधिगतिर्भवति इति नैयायिकानां सिद्धान्तः। अन्ते च जगत्कर्तारं तमेव परमात्मानं ग्रन्थकारमुखेन प्रणमन् स्वीयां सरस्वतीं समुपसंहरामि। नमस्कारः।